सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदम् सर्वं यद्भूतं यच्च भव्यम्। उतामृतत्वस्येषा नो यदन्नेनातिरोहति। एतावानस्य महिमातो ज्यायांश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि। त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येह भवत्पुनः। ततो विश्वम् व्यक्रामत्साशनानशने अभि। तस्माद्विराळजायत विराजो अधिपूरुषः। स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतन्वत। वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः। तं यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः। तेन देवा अजजन्त साध्या ऋषयश्च ये। तस्माद्यज्ञात्सर्वहुतः सम्भृतम् पृषदाज्यम्। पशून्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात्सर्वहुतऋचः सामानि जज्ञिरे। छन्दांसि जज्ञिरे तस्माद्यजुस्तस्मादजायत। तस्मादश्वा अजायन्त ये केचोभजादतः। गावो जज्ञिरे।